निजेश्वर शौरिवचो निशम्य समाव्रजन् अध्वनिभीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य कञ्चित्पदार्थं शरणं गतस्त्वां निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः त्वत्पादितं घोरपिशाचदेहं देहुर्विधुरेतकुटारकृत्तं त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन् उच्चतरो हि धूमः शङ्कामदादागरवः किमेषः किं चान्तनो गौकुलवोदवेदी मदङ्गसङ्गस्य बलं न दूरे क्षणेन तावद् भवदामपि स्यात् इत्युल्लपन्वल्लभतल्लजेभ्यः त्वं पूतनाम् आतनुताः सुगन्धिं चित्रं पिशाच्या न हतः कुमारः चित्रं पुरैवागति शौरिनेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसे न्यमाक्षीत् दिने दिने प्रतिवृद्धलक्ष्मीः अक्षीणमाङ्गल्यशतो व्रजोऽयं भवन्निवासादयुवासुदेव प्रमोदसान्द्रपरितो विरेजे गृहेषु ते कोमलरूपहासमिदः कथा सङ्कुलितः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागदा प्रत्यहमत्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन येह्येहि मामित्युपसार्य पाणि त्वयीश किं किं न कृतं वधूभिः भवत्वपु स्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालम्बिलोलम्ब तुलाम् अलासीः निपाययन्ती स्तनमङ्गगं त्वां विलोकयन्ती वदनं हसन्ती दशाम्यशोदा कदमां न भेजे सदादृशः पाहि हरे गदान्मां सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।